राणी त्रिपुरा बाला माया त्रिपुरसुन्दरी सुन्दरी सौभाग्यवती क्लीङ्कारी सर्वमङ्गला ह्रीङ्कारी स्कन्दजननी परा पञ्चदशाक्षरी त्रिलोकी मोहनाधीशा सर्वेशी सर्वरूपिणी सर्वसंक्षोभिणी पूर्णा नवमुद्रेश्वरी शिवा अनङ्गकुसुमाख्याता अनङ्गा भुवनेश्वरी। जप्यास्तव्या श्रुतिर्नित्या नित्यक्लिन्नामृतोद्भवा मोहिनी परमानन्दा कामेशतरुणाकला कलावती भगवती पद्मरागकिरीटिनी सौगन्धिनी सरिद्वीणी मन्त्रिणी मन्त्ररूपिणी तत्त्वत्रयी तत्त्वमयी सिद्धा त्रिपुरवासिनी श्रीर्मतिश्च महादेवी कौलिनी परदेवता। कैवल्यरेखावशिनी सर्वेशी सर्वमातृका विष्णुस्वसा देवमाता सर्वसम्पत्प्रदायिनी किङ्करी माता गीर्वाणी सुरापानानुमोदिनी आधारा हितपत्नीका स्वाधिष्ठानसमाश्रया अनाहताब्जनिलया मणिपूरसमाश्रया आज्ञा पद्मासनासीना विशुद्धस्थलसंस्थिता। अष्टात्रिंशत्कलामूर्तिः सुषुम्ना चारुमध्यमा योगेश्वरी मुनिध्येया परब्रह्मस्वरूपिणी चतुर्भुजा चन्द्रचूडा पुराणागमस्वरूपिणी ऐङ्कारादिमहाविद्या पञ्चप्रणवरूपिणी भूतेश्वरी भूतमयी पञ्चाशद्वर्णरूपिणी षोढान्यासमहाभूषा कामाक्षी दशमातृका। आधारशक्तितरुणी लक्ष्मी त्रिपुरभैरवी शाम्भवी सच्चिदानन्दा सच्चिदानन्दरूपिणी माङ्गल्यदायिनी मान्या सर्वमङ्गलकारिणी योगलक्ष्मी भोगलक्ष्मी राज्यलक्ष्मी त्रिकोणगा सर्वसौभाग्यसम्पन्ना सर्वसम्पत्तिदायिनी नवकोणपुरावासा बिन्दुत्रयसमन्विता। कल्याणी त्रिपुरा बाला माया त्रिपुरसुन्दरी सुन्दरी सौभाग्यवती क्लीङ्कारी सर्वमङ्गला ह्रीङ्कारी स्कन्दजननी परा पञ्चदशाक्षरी त्रिलोकी मोहनाधीशा सर्वेशी सर्वरूपिणी सर्वसंक्षोभिणी पूर्णा नवमुद्रेश्वरी शिवा अनङ्गकुसुमाख्याता अनङ्गा भुवनेश्वरी। जप्यास्तव्या श्रुतिर्नित्या नित्यक्लिन्नामृतोद्भवा मोहिनी परमानन्दा कामेशतरुणाकला कलावती भगवती पद्मरागकिरीटिनी सौगन्धिनी सरिद्वीणी मन्त्रिणी मन्त्ररूपिणी तत्त्वत्रयी तत्त्वमयी सिद्धा त्रिपुरवासिनी श्रीर्मतिश्च महादेवी कौलिनी परदेवता। कैवल्यरेखावशिनी सर्वेशी सर्वमातृका विष्णुस्वसा देवमाता सर्वसम्पत्प्रदायिनी किङ्करी माता गीर्वाणी सुरापानानुमोदिनी। आधारा हितपत्नीका स्वाधिष्ठानसमाश्रया अनाहताब्जनिलया मणिपूरसमाश्रया आज्ञा पद्मासनासीना विशुद्धस्थलसंस्थिता। अष्टात्रिंशत्कलामूर्तिः सुषुम्ना चारुमध्यमा योगेश्वरी मुनिध्येया परब्रह्मस्वरूपिणी चतुर्भुजा चन्द्रचूडा पुराणागमस्वरूपिणी ऐङ्कारादिमहाविद्या पञ्चप्रणवरूपिणी भूतेश्वरी भूतमयी पञ्चाशद्वर्णरूपिणी षोढान्यासमहाभूषा कामाक्षी दशमातृका। आधारशक्तितरुणी लक्ष्मी त्रिपुरभैरवी शाम्भवी सच्चिदानन्दा सच्चिदानन्दरूपिणी माङ्गल्यदायिनी मान्या सर्वमङ्गलकारिणी योगलक्ष्मी भोगलक्ष्मी राज्यलक्ष्मी त्रिकोणगा सर्वसौभाग्यसम्पन्ना सर्वसम्पत्तिदायिनी नवकोणपुरावासा बिन्दुत्रयसमन्विता। कल्याणी त्रिपुरा बाला माया त्रिपुरसुन्दरी सुन्दरी सौभाग्यवती क्लीङ्कारी सर्वमङ्गला ह्रीङ्कारी स्कन्दजननी परा पञ्चदशाक्षरी त्रिलोकी मोहनाधीशा सर्वेशी सर्वरूपिणी सर्वसंक्षोभिणी पूर्णा नवमुद्रेश्वरी शिवा अनङ्गकुसुमाख्याता अनङ्गा भुवनेश्वरी। जप्यास्तव्या श्रुतिर्नित्या नित्यक्लिन्नामृतोद्भवा मोहिनी परमानन्दा कामेशतरुणाकला कलावती भगवती पद्मरागकिरीटिनी सौगन्धिनी सरिद्वीणी मन्त्रिणी मन्त्ररूपिणी तत्त्वत्रयी तत्त्वमयी सिद्धा त्रिपुरवासिनी श्रीर्मतिश्च महादेवी कौलिनी परदेवता। कैवल्यरेखावशिनी सर्वेशी सर्वमातृका विष्णुस्वसा देवमाता सर्वसम्पत्प्रदायिनी किङ्करी माता गीर्वाणी सुरापानानुमोदिनी आधारा हितपत्नीका स्वाधिष्ठानसमाश्रया अनाहताब्जनिलया मणिपूरसमाश्रया आज्ञा पद्मासनासीना विशुद्धस्थलसंस्थिता। अष्टात्रिंशत्कलामूर्तिः सुषुम्ना चारुमध्यमा योगेश्वरी मुनिध्येया परब्रह्मस्वरूपिणी चतुर्भुजा चन्द्रचूडा पुराणागमस्वरूपिणी ऐङ्कारादिमहाविद्या पञ्चप्रणवरूपिणी भूतेश्वरी भूतमयी पञ्चाशद्वर्णरूपिणी षोढान्यासमहाभूषा कामाक्षी दशमातृका। आधारशक्तितरुणी लक्ष्मी त्रिपुरभैरवी शाम्भवी सच्चिदानन्दा सच्चिदानन्दरूपिणी माङ्गल्यदायिनी मान्या सर्वमङ्गलकारिणी योगलक्ष्मी भोगलक्ष्मी राज्यलक्ष्मी त्रिकोणगा सर्वसौभाग्यसम्पन्ना सर्वसम्पत्तिदायिनी नवकोणपुरावासा बिन्दुत्रयसमन्विता। कल्याणी त्रिपुरा बाला माया त्रिपुरसुन्दरी सुन्दरी सौभाग्यवती क्लीङ्कारी सर्वमङ्गला ह्रीङ्कारी स्कन्दजननी परा पञ्चदशाक्षरी त्रिलोकी मोहनाधीशा सर्वेशी सर्वरूपिणी सर्वसंक्षोभिणी पूर्णा नवमुद्रेश्वरी शिवा अनङ्गकुसुमाख्याता अनङ्गा भुवनेश्वरी। जप्यास्तव्या श्रुतिर्नित्या नित्यक्लिन्नामृतोद्भवा मोहिनी परमानन्दा कामेशतरुणाकला कलावती भगवती पद्मरागकिरीटिनी सौगन्धिनी सरिद्वीणी मन्त्रिणी मन्त्ररूपिणी तत्त्वत्रयी तत्त्वमयी सिद्धा त्रिपुरवासिनी श्रीर्मतिश्च महादेवी कौलिनी परदेवता। कैवल्यरेखावशिनी सर्वेशी सर्वमातृका विष्णुस्वसा देवमाता सर्वसम्पत्प्रदायिनी किङ्करी माता गीर्वाणी सुरापानानुमोदिनी आधारा हितपत्नीका स्वाधिष्ठानसमाश्रया अनाहताब्जनिलया मणिपूरसमाश्रया आज्ञा पद्मासनासीना विशुद्धस्थलसंस्थिता। अष्टात्रिंशत्कलामूर्तिः सुषुम्ना चारुमध्यमा योगेश्वरी मुनिध्येया परब्रह्मस्वरूपिणी चतुर्भुजा चन्द्रचूडा पुराणागमस्वरूपिणी ऐङ्कारादिमहाविद्या पञ्चप्रणवरूपिणी भूतेश्वरी भूतमयी पञ्चाशद्वर्णरूपिणी षोढान्यासमहाभूषा कामाक्षी दशमातृका। आधारशक्तितरुणी लक्ष्मी त्रिपुरभैरवी शाम्भवी सच्चिदानन्दा सच्चिदानन्दरूपिणी माङ्गल्यदायिनी मान्या सर्वमङ्गलकारिणी योगलक्ष्मी भोगलक्ष्मी राज्यलक्ष्मी त्रिकोणगा सर्वसौभाग्यसम्पन्ना सर्वसम्पत्तिदायिनी नवकोणपुरावासा बिन्दुत्रयसमन्विता। कल्याणी त्रिपुरा बाला माया त्रिपुरसुन्दरी सुन्दरी सौभाग्यवती क्लीङ्कारी सर्वमङ्गला ह्रीङ्कारी स्कन्दजननी परा पञ्चदशाक्षरी त्रिलोकी मोहनाधीशा सर्वेशी सर्वरूपिणी सर्वसंक्षोभिणी पूर्णा नवमुद्रेश्वरी शिवा अनङ्गकुसुमाख्याता अनङ्गा भुवनेश्वरी। जप्यास्तव्या श्रुतिर्नित्या नित्यक्लिन्नामृतोद्भवा मोहिनी परमानन्दा कामेशतरुणाकला कलावती भगवती पद्मरागकिरीटिनी सौगन्धिनी सरिद्वीणी मन्त्रिणी मन्त्ररूपिणी तत्त्वत्रयी तत्त्वमयी सिद्धा त्रिपुरवासिनी श्रीर्मतिश्च महादेवी कौलिनी परदेवता। कैवल्यरेखावशिनी सर्वेशी सर्वमातृका विष्णुस्वसा देवमाता सर्वसम्पत्प्रदायिनी। किङ्करी माता गीर्वाणी सुरापानानुमोदिनी। आधारा हितपत्नीका स्वाधिष्ठानसमाश्रया। अनाहताब्जनिलया मणिपूरसमाश्रया। आज्ञा पद्मासनासीना विशुद्धस्थलसंस्थिता। 38 कलामूर्तिः सुषुम्ना चारुमध्यमा। योगेश्वरी मुनिध्येया परब्रह्मस्वरूपिणी। चतुर्भुजा चन्द्रचूडा पुराणागमस्वरूपिणी। ऐङ्कारादिमहाविद्या पञ्चप्रणवरूपिणी। भूतेश्वरी भूतमयी पञ्चाशद्वर्णरूपिणी। षोढान्यासमहाभूषा कामाक्षी दशमातृका। आधारशक्तितरुणी लक्ष्मी त्रिपुरभैरवी। शाम्भवी सच्चिदानन्दा सच्चिदानन्दरूपिणी। माङ्गल्यदायिनी मान्या सर्वमङ्गलकारिणी। योगलक्ष्मी भोगलक्ष्मी राज्यलक्ष्मी त्रिकोणगा। सर्वसौभाग्यसम्पन्ना सर्वसम्पत्तिदायिनी। नवकोणपुरावासा बिन्दुत्रयसमन्विता। कल्याणी त्रिपुरा बाला माया त्रिपुरसुन्दरी। सुन्दरी सौभाग्यवती क्लीङ्कारी सर्वमङ्गला। ह्रीङ्कारी स्कन्दजननी परा पञ्चदशाक्षरी। त्रिलोकी मोहनाधीशा सर्वेशी सर्वरूपिणी। सर्वसंक्षोभिणी पूर्णा नवमुद्रेश्वरी शिवा। अनङ्गकुसुमाख्याता अनङ्गा भुवनेश्वरी। जप्यास्तव्या श्रुतिर्नित्या नित्यक्लिन्नामृतोद्भवा। मोहिनी परमानन्दा कामेशतरुणाकला। कलावती भगवती पद्मरागकिरीटिनी। सौगन्धिनी सरिद्वीणी मन्त्रिणी मन्त्ररूपिणी। तत्त्वत्रयी तत्त्वमयी सिद्धा त्रिपुरवासिनी। श्रीर्मतिश्च महादेवी कौलिनी परदेवता। कैवल्यरेखावशिनी सर्वेशी सर्वमातृका। विष्णुस्वसा देवमाता सर्वसम्पत्प्रदायिनी। किङ्करी माता गीर्वाणी सुरापानानुमोदिनी। आधारा हितपत्नीका स्वाधिष्ठानसमाश्रया। अनाहताब्जनिलया मणिपूरसमाश्रया। आज्ञा पद्मासनासीना विशुद्धस्थलसंस्थिता। 38 कलामूर्तिः सुषुम्ना चारुमध्यमा। योगेश्वरी मुनिध्येया परब्रह्मस्वरूपिणी। चतुर्भुजा चन्द्रचूडा पुराणागमस्वरूपिणी। ऐङ्कारादिमहाविद्या पञ्चप्रणवरूपिणी। भूतेश्वरी भूतमयी पञ्चाशद्वर्णरूपिणी। षोढान्यासमहाभूषा कामाक्षी दशमातृका। आधारशक्तितरुणी लक्ष्मी त्रिपुरभैरवी। शाम्भवी सच्चिदानन्दा सच्चिदानन्दरूपिणी। माङ्गल्यदायिनी मान्या सर्वमङ्गलकारिणी। योगलक्ष्मी भोगलक्ष्मी राज्यलक्ष्मी त्रिकोणगा। सर्वसौभाग्यसम्पन्ना सर्वसम्पत्तिदायिनी नवकोणपुरावासा बिन्दुत्रयसमन्विता। इति श्रीबालाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।